अथाष्टमोऽध्यायः ब्राह्मणोवाच सुखमैन्द्रियकम् राजन् स्वर्गे नरक एव च देहिनाम् यद्यथा दुःखम् तस्मान्नेच्छेत तद्बुधा ग्रासम् सुमृष्टम् बिरसम् महान्तम् स्तोकमेव वा यजर्च्छयैवापतितम् ग्रसेदाजगरो क्रियः शयिताहानि भूरिणि निराहारोऽनुपक्रमः यदि नोपनमेद्ग्रासो महाहिरिवदिष्टभुक् ओजः सहो बलयुतम् बिभ्रद्देहमकर्मगम् शयानो वीतनिद्रश्च नेहेतेन्द्रियवानपि मुनिः प्रसन्नगम्भीरो दुर्विगाह्यो दुरत्ययः अनन्तपारो यक्षोभ्यः स्तिमितोद इवार्णवः समृद्धकामो हीनो वा नारायणपरो मुनिः नोत्सर्प्येत न शुष्येत सरिद्भिरिव सागरः दृष्ट्वा स्त्रियम् देवमायाम् मायाम् तद्भावैरजितेन्द्रियः प्रलोभितः पतत्यन्धे तमस्याग्नौ पतङ्गवत् योषिद्धिरण्याभरणाम्बरादि द्रव्येषु मायारचितेषु मूढ प्रलोभितात्मा ह्युपभोगबुद्ध्या पतङ्गवन्नश्यति नष्टदृष्टिः स्तोकम् स्तोकम् ग्रसेद् देहो वर्तेत यावता गृहाण हिंसन्नातिष्ठेद् वृत्तिम् माधुकरीम् मुनिः अणुभ्यश्च महद्भ्यश्च शास्त्रेभ्यः कुशलो नरः सर्वतः सारमादद्यात् पुष्पेभ्य इव षट्पदः सायन्तनम् श्वस्तनम् वा न सङ्गृह्णीत भिक्षितम् पाणिपात्रोदरामत्रो मक्षिकेवो न सङ्ग्रही सायन्तनम् श्वस्तनम् वा नलं संग्रहनी तबिक्षु कहा मक्षिका सहते नविनश्यते पदापि युवतीं विक्षुर नस्प्रिशेदारवी मपि स्प्रिशन बध्येत अध्ययतो करिण्या अंगसंगतः नाधिकचेत्त्व्रियं प्राग्या करिहिचन मृत्युमात्मनः बलाधिकैः स गजैर अन्येत गजैरन्यैर्गजो यथा न देयम् नोपभोग्यम् च लुब्धैर्यद्दुःखसञ्चितम् भुङ्क्ते तदपि तच्चान्यो अन्यो मधुहेवार्थविन्मधु सुदुःखोपार्जितैर्वित्तै राशासानाम् गृहाशिषः मधुहे वाग्रतो बुंदे यतिर बहि ग्रीहमेदीनम् ग्राम्यगीतम् नशुन्याद् यतिर बनजरहां कुजित सिख्येत हरिनाद बद्धान् मृगायोर् गीतमोहितः नृत्यवादित्र गीतानि ज्योशन ग्राम्यानि योषिदम् आसाम् क्रीडनको वश्य ऋष्यशृङ्गो मृगीसुतः जिह्वयाति प्रमासिन्या जनोरस विमोहितः मृत्युमृच्छत्य सद्बुद्धिर् मीनस्तु बडिशैर्यथा इन्द्रियाणि जयन्त्याशु निराहारामनीषिणः वर्जयित्वा तु रसनम् तन्निरन्नस्य वर्धते तावज्जितेन्द्रियो न स्यात् विजितान्येन्द्रियः पुमान् नो जये दर्शनम् यावज्जितम् सर्वम् जितेरसे विदेह नगरे पुरा तस्यामे मे शिक्षितम् किञ्चिन्निबोध नृपनन्दन सा स्वैरण्ये कदा कान्तम् सङ्केत उपनेष्यति अभूत्काले बहिर्द्वारि बिभ्रतीरूपमुत्तमम् मार्ग आगच्छतो वीक्ष्य पुरुषान्पुरुषर्षभा तान् शुक्लतान् वित्तवतः कान्तान् मेनेऽर्थकामुका आगते स्वपयातेषु सा सङ्केतोपजीविनी अप्यन्यो वित्तवान् कोऽपि मामुपैष्यति भूरिदः एवम् दुराशया ध्वस्तनिद्रा द्वार्यवलम्बति निर्गच्छन्ति प्रविशति निशीथम् समपद्यत तस्या वित्ताशया शुष्यत् वक्त्राया दीनचेतसः निर्वेदः परमो जज्ञे चिन्ता हेतुः सुखावः तस्या निर्विण्णचित्ताया गीतम् शृणु यथा मम निर्वेद आशापाशानाम् पुरुषस्य यथा इह्यसे निर्वेदो देहबन्धम् जिहासति यथाभिज्ञानरहितो मनुजो ममताम् नृपो पिङ्गलोवाचो अहो मे मोहविततिम् पश्यता विजितात्मनः या दशतः कामम् कामये येन बालिशा सन्तम् समीपे रमणम् रतिप्रदम् वित्तप्रदम् नित्यमिमम् विहाय अकामदम् दुःखभयावधिशोक मोहप्रदम् तुच्छमहम् भजे ग्या अहो मयात्मा परितापितो वृथा साङ्केतवृत्त्यातिविगर्ह्य वार्तया त्रैणान्नराद् यार्थतृशोऽनुशोच्यात् कीर्तेन वित्तम् रतिमात्मनेच्छति यदस्थिभिर्निर्मितवंशवंश्या वंश स्थूणम् त्वचारोमनखैः पिनद्धम् क्षरन्नवद्वारमगारमेतत् बिण्मूत्रपूर्णम् मदुपैति कान्या। विदेहानाम् पुरेह्यस्मिन् अहमेकैव मूढधीः यान्यमिच्छन्त्य सत्यस्मादात्मदात् काममच्युतात् सुहृत् प्रेष्ठतमो नाथ आत्मा चायम् शरीरिणाम् तम् विक्रीयात्मनैवाहम् रमेणेना यथा रमा कियत्प्रियम् कामाये कामदानराः आद्यन्तवन्तो भार्याय देवावा कालविद्रुताः नूनम् मे प्रीतो विष्णुः केनापि कर्मणा निर्भेदोऽयम् दुराशाय यन्मे जातः सुखावः मैवम् स्युर्मन्द्यायाः क्लेशः निर्भेदहेतवः येनानुबन्धम् निर्हृत्य पुरुषः शममृच्छति तेनोपकृतमादाय शिरसा ग्राम्यसङ्गता त्यक्त्वा दुराशाः शरणम् तमधीश्वरम् सन्तुष्टा श्रद्धदत्येतत् यथा लाभेन जीवति विहराम्यमुनैवाह मात्मना रमणेन वै संसारकूपे पतितम् विषयैर्मुषिते क्षणम् ग्रस्तम् कालाहिनात्मानम् कोऽन्यस्त्रातुमधीश्वरः आत्मैव ह्यात्मनो गोप्ता निर्विद्येत यदाखिलात् अप्रमत्त इदम् पश्येत् ग्रस्तम् कालाहिना जगत् ब्राह्मणोवाच एवम् व्यवसितमतिर् दुराशाम् कान्ततर्षजाम् छित्त्वोपशममास्थाय शय्यामुपविवेशसा आशाहि हि परमम् दुःखम् नैराश्यम् परमम् सुखम् यथा सच्छिद्य सुखम् सुष्वापपिङ्गला इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् एकादश अष्टमोऽध्यायः